सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् शान्ति शान्ति शान्तिः सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै शान्ति शान्ति शान्तिः अथ पुरुषो वै नारायणं ज्योतिरापः प्रथमे विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणात् इन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणात् द्वादशादित्यावसवस्तर्वाणि च छन्दोगुंसि नारायणादेव समवर्त्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते ॐ अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः द्यावा पृथिव्यै च नारायणः कालश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एतेदं सर्वं यद्भूतं यच्च भव्यं निष्कलो निरञ्जयो निर्विकल्पो निराख्यातश्चिद्भूतेको नारायणः न द्वितीयोऽस्ति कश्चित् य एतौ वेद स विष्णुरेव भवति स विष्णुरेव